श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। राक्षसांश्च महाकायान् नानाप्रहरणोद्यतान् राक्षसांश्च महाकायान् नानाप्रहरणोद्यतान् रक्तां श्वेतां सितांश्चापि हरितांश्च महाजवान् रक्तां श्वेतां सितांश्चापि हरितांश्च महाजवान् राक्षसांश्च महाकायान् नानाप्रहरणोद्यतान् रक्तान् श्वेतान् सितांश्चापि हरितांश्च महाजवान्। कुलीनान् रूपसम्पन्नान् गजान् परगजारुजान् कुलीनान् रूपसम्पन्नान् गजान् परगजारुजान् निष्ठितान् गजशिक्षायाम् ऐरावत समान युधि निष्ठितान् गजशिक्षायाम् ऐरावत समान युधि कुलीनान् रूपसम्पन्नान् गजान् परगजारुजान् निष्ठितान् गजशिक्षायाम् ऐरावत समान्युधि निहन्त्रून् परसैन्यानाम् गृहे तस्मिन् ददर्श सः निहन्त्रून् परसैन्यानाम् गृहे तस्मिन् ददर्श सः शरतश्च यथा मेघान् स्रवतश्च यथा गिरीन् शरतश्च यथा मेघान् स्रवतश्च यथा गिरीन् निहन्त्रून् परसैन्यानाम् गृहे तस्मिन् ददर्श सः शरतश्च यथा मेघान् स्रवतश्च यथा गिरीन् मेघस्तनित निर्घोषान् दुर्धर्षान् समरे परैः मेघस्तनित निर्घोषान् दुर्धर्षान् समरे परैः सहस्रं वाहिनीस्तत्र जाम्बूनद परिष्कृताः सहस्रं वाहिनीस्तत्र जाम्बूनद परिष्कृताः मेघस्तनित निर्घोषान् दुर्दर्शान् समरे परैः सहस्रं वाहिनीस्तत्र जाम्बूनद परिष्कृताः ददर्श राक्षसेन्द्रस्य रावणस्य निवेशने ददर्श राक्षसेन्द्रस्य रावणस्य निवेशने शिबिका विविधाकाराः सकपिर्मारुतात्मजः शिबिका विविधाकाराः सकपिर्मारुतात्मजः तदर्श राक्षसेन्द्रस्य रावणस्य निवेशने शिबिका विविधाकाराः सकपिर्मारुतात्मजः हेमजाल
हेमजालपरिच्छन्नाः हेमजालपरिच्छन्नाः तरुणादित्यवर्चसः तरुणादित्यवर्चसः हेमजालपरिच्छन्नाः हेमजालपरिच्छन्नाः तरुणादित्यवर्चसः तरुणादित्यवर्चसः लतागृहाणि चित्राणि लतागृहाणि चित्राणि चित्रशालागृहाणि च चित्रशालागृहाणि च लतागृहाणि चित्राणि लतागृहाणि चित्राणि चित्रशालागृहाणि च चित्रशालागृहाणि च हेमजालपरिच्छन्नाः तरुणादित्यवर्चसः लतागृहाणि चित्राणि चित्रशालागृहाणि च क्रीडागृहाणि चान्यानि क्रीडागृहाणि चान्यानि दारुपर्वतकानपि दारुपर्वतकानपि क्रीडागृहाणि चान्यानि क्रीडागृहाणि चान्यानि दारुपर्वतकानपि दारुपर्वतकानपि कामस्य गृहकं रम्यम् कामस्य गृहकं रम्यम् दिवा गृहकमेव च दिवा गृहकमेव च कामस्य गृहकं रम्यम् कामस्य गृहकं रम्यम् दिवा गृहकमेव च दिवा गृहकमेव च क्रीडागृहाणि चान्यानि दारुपर्वतकानपि कामस्य गृहकं रम्यम् दिवा गृहकमेव च ददर्श राक्षसेन्द्रस्य ददर्श राक्षसेन्द्रस्य रावणस्य निवेशने रावणस्य निवेशने ददर्श राक्षसेन्द्रस्य ददर्श राक्षसेन्द्रस्य रावणस्य निवेशने रावणस्य निवेशने समन्दरगिरिप्रख्यम् समन्दरगिरिप्रख्यम् मयूरस्थानसङ्कुलम् मयूरस्थानसङ्कुलम् समन्दरगिरिप्रख्यम् समन्दरगिरिप्रख्यम् मयूरस्थानसङ्कुलम् मयूरस्थानसङ्कुलम् ददर्श राक्षसेन्द्रस्य रावणस्य निवेशने समन्दरगिरिप्रख्यम् मयूरस्थानसङ्कुलम् ध्वजयष्टिभिराकीर्णम् ध्वजयष्टिभिराकीर्णम् ददर्श भवनोत्तमम् ददर्श भवनोत्तमम् ध्वजयष्टिभिराकीर्णम् ध्वजयष्टिभिराकीर्णम् ददर्श भवनोत्तमम् ददर्श भवनोत्तमम् अनेकरत्नसङ्कीर्णम् अनेकरत्नसङ्कीर्णम् निधिजालसमावृतम् निधिजालसमावृतम् अनेकरत्नसङ्कीर्णम् अनेकरत्नसङ्कीर्णम् निधिजालसमावृतम् निधिजालसमावृतम् ध्वजयष्टिभिराकीर्णम् ददर्श भवनोत्तमम् अनेकरत्नसङ्कीर्णम् निधिजालसमावृतम् धीरनिष्ठितकर्मान्तम् धीरनिष्ठितकर्मान्तम् गृहं भूतपतेरिव गृहम् भूतपतेरिव धीरनिष्ठितकर्मान्तम् धीरनिष्ठितकर्मान्तम् गृहं भूतपतेरिव गृहम् भूतपतेरिव अर्चिर्भिश्चापि रत्नानाम् अर्चिर्भिश्चापि रत्नानाम् तेजसा रावणस्य च तेजसा रावणस्य च अर्चिर्भिश्चापि रत्नानाम् अर्चिर्भिश्चापि रत्नानाम् तेजसा रावणस्य च तेजसा रावणस्य च धीरनिष्ठितकर्मान्तम् गृहम् भूतपतेरिव अर्चिर्भिश्चापि रत्नानाम् तेजसा रावणस्य च वीरराजाथ तद्वेष्म वीरराजात तद्वेष्म रश्मिमानिव रश्मिभिः रश्मिमानिव रश्मिभिः वीरराजाथ तद्वेष्म वीरराजात तद्वेष्म
रश्मिमानिव रश्मिभिः रश्मिमानिव रश्मिभिः जाम्बूनदमयान्येव जाम्बूनदमयान्येव शयनान्यासनानि च शयनान्यासनानि च जाम्बूनदमयान्येव जाम्बूनदमयान्येव शयनान्यासनानि च शयनान्यासनानि च वीरराजात तद्वेश्म रश्मिमानिव रश्मिभिः जाम्बूनदमयान्येव शयनान्यासनानि च भाजनानि च शुभ्राणि भाजनानि च शुभ्राणि ददर्श हरियूथपः ददर्श हरियूथपः भाजनानि च शुभ्राणि भाजनानि च शुभ्राणि ददर्श हरियूथपः ददर्श हरियूथपः मध्वासवकृतक्लेदम् मध्वासवकृतक्लेदम् मणिभाजनसङ्कुलम् मणिभाजनसङ्कुलम् मध्वासवकृतक्लेदम् मध्वासवकृतक्लेदम् मणिभाजनसङ्कुलम् मणिभाजनसङ्कुलम् भाजनानि च शुभ्राणि ददर्श हरियूथपः मध्वासवकृतक्लेदम् मणिभाजनसङ्कुलम् मनोरमम सम्बाधम् मनोरमम सम्पादम् कुबेरभवनं यथा कुबेरभवनं यथा मनोरमम सम्बाधम् मनोरमम सम्पादम् कुबेरभवनं यथा कुबेरभवनं यथा नूपुराणां च घोषेण नूपुराणां च घोषेण काञ्चीनां निनदेन च काञ्चीनां निनदेन च नूपुराणां च घोषेण नूपुराणां च घोषेण काञ्चीनां निनदेन च काञ्चीनां निनदेन च मनोरमम सम्पादम् कुबेरभवनं यथा नूपुराणां च घोषेण काञ्चीनां निनदेन च मृदङ्गतलघोषैश्च मृदङ्गतलघोषैश्च घोषवद्भिर्विनादितम् घोषवद्भिर्विनादितम् मृदङ्गतलघोषैश्च मृदङ्गतलघोषैश्च घोषवद्भिर्विनादितम् घोषवद्भिर्विनादितम् प्रासादसङ्घातयुतम् प्रासादसङ्घातयुतम् श्रीरत्नशतसङ्कुलम् श्रीरत्नशतसङ्कुलम् प्रासादसङ्घातयुतम् प्रासादसङ्घातयुतम् श्रीरत्नशतसङ्कुलम् श्रीरत्नशतसङ्कुलम् सुव्यूढकक्षम् हनुमान् सुव्यूढकक्ष्यम् हनुमान् प्रविवेश महागृहम् प्रविवेश महागृहम् सुव्यूढकक्षम् हनुमान् सुव्यूढकक्ष्यम् हनुमान् प्रविवेश महागृहम् प्रविवेश महागृहम् मृदङ्गतलघोषैश्च घोषवद्भिर्विनादितम् प्रासादसङ्घातयुतम् श्रीरत्नशतसङ्कुलम् सुव्यूढकक्ष्यम् हनुमान् प्रविवेश महागृहम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकाया संहितायां सुन्दरकाण्डे रावणगृहावेक्षणं नाम षष्ठः सर्गः श्रीहरये नमः जानकीकान्तस्मरणम् राम राम